उल्टे हाथ में चावल ले लो, सभी तुम भी ले लेना। ओंकारं कामदं मोक्षदं च ओंकार पूजयामि स्थापयामि नमो नमः। ओम ब्रह्माणां चतुर्मुखं गायत्री सहितं ब्रह्मणे पूजयामि स्थापयामि। ओम ब्रह्मणे नमो नमः। ओम केशवं पुण्यकाक्षं रुक्मणी सहितं श्री विष्णुवे पूजयामि स्थापयामि। ओम विष्णुवे नमो नमः। ओम शिवशंकर ईशानां द्वादशनां त्रिलोचनं नमः शिवाय पूजयामि स्थापयामि नमो नमः। ओम समुद्रन्ना लक्ष्मी पूजयामि स्थापयामि लक्ष्मी देवाय नमो नमः। ओम लक्ष्मीनारायणाभ्यो नमः। उमा महेश्वराभ्यो नमः। सचिपुंद्राभ्यो नमः। मातृ चमलो कमलोभ्यो नमः। इष्ट देवताभ्यो नमः। कुल देवताभ्यो नमः। ग्राम देवताभ्यो नमः। स्थान देवताभ्यो नमः। पंचलोकपालभ्यो नमः। दशो दिक्पालभ्यो नमः। प्रधान देवाय नमः। सर्वे देवेभ्यो नमः। सर्वादभ्यो नमः। श्रीमंगा गणपते सिद्धिभूते सिद्धा श्रीमंगा गणपते नमो नमः। जल से स्नान करा दो। गंगे कमलादि सिंधु पंचोंकारादि देवाभ्यो नमो नमः। ओम समर्पयामि नमो नमः। सिंदूरम सौरम चंद्रम त्रिताम चावल छोड़ देना, क्षताम समर्पयामि। फूल छोड़ देना, मल्यादि निशुक मल्यादि दान धूप समर्पयामि। दीपम दीप हाथ दोनों तरफ। ओम नाभ्यासी बताते जातो नाभ्यासी रक्षेणम फलम समर्पयामि। पंचोंकारादि देवाय नमो नमः। जल विराजम तदियम गोविंदम तुभ्यमेव समर्पये। थोड़ा सा पान के पत्ते तोड़ कर डालो। तांबूलम पुण्य फलम समर्पयामि। द्रव्य दक्षिणा चावल चढ़ा दो। द्रव्य दक्षिणा समर्पयामि नमो नमः। ओम कर्पूरगौरं करुणावतारं संसार।